संकटनाशन श्रीगणेशस्तोत्रम्। श्रीगणेशाय नमः। नारद उवाच प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरन्ते आयुष्कामार्थसिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेवं च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवम भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्नभव्य तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रं षण्डभिमार्षः फलं लभेत स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितम्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरन्ते आयुष्कामार्थसिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेवं च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवम भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्नभव्य तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रं षण्डभिमार्षः फलं लभेत स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितम्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरन्ते आयुष्कामार्थसिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेवं च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवम भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्नभव्य तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रं षण्डभिमार्षः फलं लभेत स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा
गणेशाय प्रसादितं। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरन्ते आयुष्कामार्थसिद्ध्यकं। प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेवं च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवम भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्नभव्य तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रं षण्डभिमार्षः फलं लभेत् स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितम्। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरन्ते आयुष्कामार्थसिद्ध्यकं। प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेवं च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवम भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्नभव्य तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रं षण्डभिमार्षः फलं लभेत् स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरन्ते आयुष्कामार्थसिद्ध्यकं। प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेवं च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवम भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्नभव्य तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रं षण्डभिमार्षः फलं लभेत् स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरन्ते
आयुष्कामार्थसिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेवं च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवं भालचन्द्रं च दशं तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्नभव्य तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रं षण्डभीमार्षः फलं लभेत् स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरनित्ये आयुष्कामार्थसिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेवं च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवं भालचन्द्रं च दशं तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्नभव्य तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रं षण्डभीमार्षः फलं लभेत् स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरनित्ये आयुष्कामार्थसिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेवं च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवं भालचन्द्रं च दशं तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्नभव्य तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रं षण्डभीमार्षः फलं लभेत् स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरनित्ये आयुष्कामार्थसिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं
लंबोदरं पंचम च षष्ठं विक्टमेवं च सप्तम विघन राजेन्द्रं धूमवर्णं तष्टाममं नवम भालचंद्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्न भव्य तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रं षण्डभीमार्षः फलं लभेत् स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरनित्ये आयुष्कामार्थ सिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचम च षष्ठं विक्टमेवं च सप्तम विघन राजेन्द्रं धूमवर्णं तष्टाममं नवम भालचंद्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्न भव्य तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रं षण्डभीमार्षः फलं लभेत् स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरनित्ये आयुष्कामार्थ सिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचम च षष्ठं विक्टमेवं च सप्तम विघन राजेन्द्रं धूमवर्णं तष्टाममं नवम भालचंद्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्न भव्य तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रं षण्डभीमार्षः फलं लभेत् स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरनित्ये आयुष्कामार्थ सिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचम च षष्ठं विक्टमेवं च सप्तम विघन राजेन्द्रं धूमवर्णं तष्टाममं नवम भालचंद्रं च
दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्नभव्ये तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रात् मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रं षण्डभिमार्षः फलं लभेत् स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरनित्ये आयुष्कामार्थसिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विक्टमेवं च सप्तमं विघ्नराजेन्द्रं धूमवर्णं तष्टाममं नवं भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्नभव्ये तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रात् मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रं षण्डभिमार्षः फलं लभेत् स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरनित्ये आयुष्कामार्थसिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विक्टमेवं च सप्तमं विघ्नराजेन्द्रं धूमवर्णं तष्टाममं नवं भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्नभव्ये तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रात् मोक्षार्थी लभते गतिम् जपेद गणपति स्तोत्रं षण्डभिमार्षः फलं लभेत् स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम् अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मरनित्ये आयुष्कामार्थसिद्ध्यकं प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विक्टमेवं च सप्तमं विघ्नराजेन्द्रं धूमवर्णं तष्टाममं नवं भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं
नाचे विघ्न भव्य तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। पुत्रार्थी लभते पुत्रात् मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रं षण्डभिमार्सुः फलं लभेत्। स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम्। अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं। भक्तवासां स्मरन्ते आयुष्कामार्थ सिद्ध्यकं। प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेवं च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवम भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं। नाचे विघ्न भव्य तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। पुत्रार्थी लभते पुत्रात् मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रं षण्डभिमार्सुः फलं लभेत्। स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम्। अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं। भक्तवासां स्मरन्ते आयुष्कामार्थ सिद्ध्यकं। प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेवं च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवम भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं। नाचे विघ्न भव्य तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। पुत्रार्थी लभते पुत्रात् मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रं षण्डभिमार्सुः फलं लभेत्। स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम्। अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं। भक्तवासां स्मरन्ते आयुष्कामार्थ सिद्ध्यकं। प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेवं च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवम भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं। नाचे विघ्न भव्य तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थी लभते विद्यां धनार्थी लभते धनं।
पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रम षण्डभिमार्षः फलं लभेत स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम्। अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मर नित्ये आयुष्कामार्थ सिद्ध्यकं। प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेवं च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवम भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्न भव्य तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रम षण्डभिमार्षः फलं लभेत स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम्। अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितं। प्रणमे शिरसा देवं गौरीपुत्रं विनायकं भक्तवासां स्मर नित्ये आयुष्कामार्थ सिद्ध्यकं। प्रथमं वक्रतुण्डं च एकदन्तकं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचम च षष्ठं विकटमेवं च सप्तम विघ्नराजेन्द्रं धूम्रवर्णं तष्टाममं नवम भालचन्द्रं च दशम तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसिन्ध्याय पठे नरं नाचे विघ्न भव्य तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रार्थ मोक्षार्थी लभते गतिम्। जपेद गणपति स्तोत्रम षण्डभिमार्षः फलं लभेत स्वस्तेरेण सिद्ध्यं च लभते नात्र संशयम्। अष्टभ्यो ब्राह्मणेष्वा लिखित्वा यः सम्प्रेत्यं तस्य विद्या भवेत् सर्वा गणेशाय प्रसादितम्।